ब्रह्मवास त्वं श्वः त्वं श्वदः त्वं हि वषट्कार शरत्मिका सुधातमक्षरे नित्ये प्रीदात्मत्रात्मिका स्थितः अर्धमात्रा स्थिता नित्वा यान सर्जा विशेषतः तमेव सा तं सावित्री तं देव जननी परा तयैव धर्जते सर्वं तयैतत्सृज्यते जगत् तयैतत्फलति देवी तमश्शन्ति सर्वदा व्रीसृष्टौ सृष्टिरूपातं स्थितिरूपा स पालने तथा संहोतिरूपानिति जगत्वस्य जगन्मयी महाविद्या महामाया महामेधा महास्मृति महामोहशो भवति महादेवी महेश्वरी प्रकृतिस्थं ईश्वरवश्य गुणत्रय विभाविनी कालरात्रिर्महारात्रि मोहरात्रि सदारुणः तं स्तिष्ठमीश्वरी तं हृष्टं बुद्धलक्षण लज्जा पुष्टि तथा तुष्टि तं शान्ति शान्तिरेव च खर्गिनी शूलिनी घोरा गदिनी सकरिणी तथा शंखिनी सपीनि बाण भूषन्धि पोरिघायुधा चिन्मे हसैमतरा शेषा चिन्मे वस्तुति सुन्दरी परा परान परनं तमेव परमेश्वरी। नमो दिव्यै महादिव्यै शिवायै शततं नमः नमः प्रकृत्यै भद्रायै नियतः प्रणतः स्मतम् रुद्रायै नमो नित्वायै गर्यै धत्रे नमो नमः जुष्णायै चन्द्रपिन्नै सुखायै शततं नमः कैलानै प्रणतः वृद्ध्यै सिद्ध्यै कुर्मो नमो नमः नीरितै भोभृतं लक्ष्मै शर्वण्यै नमो नमः दुर्गायै दुर्गपरायै स्वारायै सर्वकारिण्यै शक्त्यै तथैव कृष्णायै धूम्रायै शततं नमः अतिशयमादिरुद्रायै नतस्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै दिव्यै कृत्यै नमो नमः। या देवी सर्वभूतेषु विष्णुमयीति संविदितः नमः तस्यै नमः तस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु चेतनेत्र विधीयते नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थितः नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु निद्रारूपेण संस्थितः नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु क्षुधारूपेण संस्थितः नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थितः नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कृष्णारूपेण संस्थितः नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थितः नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थितः नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थितः नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थितः नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थितः नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थितः नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थितः नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थितः नमस्तस्यै नमः तस्यै नमः तस्यै नमो नमः। या देवी सर्वभूतेषु मातृरूपेण
संस्थितः नमः तस्मै नमः तस्मै नमः तस्मै नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थितः नमस्तस्मै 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 नमो नमः इन्द्रियाणामधिष्ठात्री भूतनंसाखिलेषु भूतचूचतस्मै व्यक्तिवेद्यै नमो नमः क्षितिरूपेण या कृष्ण एतद्व्यक्ता जगत् नमस्तस्मै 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 नमो नमः सर्वमङ्गलमङ्गले शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमस्तुते।